ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमस्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनुशृण्वन्नोतिभिः सीदसादनम् ॐ श्रीमहागणाधिपतये नमः। प्रणो देवी सरस्वती वाजेभिर्वाजनीवती धीनामवित्र्यवतु। श्रीमहासरस्वत्यै नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। श्रीगुरुभ्यो नमः। हरि ओम्। ॐ नमो भगवते रुद्राय। भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यसेम देवहितं यदायुः। स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्तिः शान्तिः शान्तिः। भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यसेम देवहितं यदायुः। स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। आपमापामपः सर्वाः अस्मादस्मादितो मुतः अग्निर्वायुश्च सूर्यश्च सह संचस्करद्दिया वायुवस्वारश्मिपतयः मरीच्यात्मानो अद्रुहः देवीर्भुवनसुवरीः पुत्रवत्वायमे सुता महानाम्नीर्महामाणाः महसो महसस्वः देवी पर्जन्यसुवरीः पुत्रवत्वायमे सुता अपास्नुष्णिमपारक्षः अपास्नुष्णिमपारघम् अपा आघ्रामपचावर्तिम् अपदेवीरितोहिता वज्रं देवीरचितागुश्च भुवनं देवसुवरीः आदित्यानदितिं देवीं योनिनोर्ध्वमुदीशत शिवानस्यन्तमा भवन्तु दिव्या आपवोषधयः सुमृडीका सरस्वती माते व्योमसन्दृशी स्मृतिप्रत्यक्षमैतिह्यम् अनुमानश्चतुष्टयम् एतैरादित्यमण्डलं सर्वैरेव विदास्यते सूर्यो मरीचिमाधत्ते सर्वस्माद्भुवनादधि तस्यापाकविशेषेण श्रुतं कालविशेषणम् नदीव प्रभवात् काचितो अक्षय्यास्यन्दते यदा तान्नद्योऽभिसमायन्ति सौरुस्सती न निवर्तते एवं नानासमुत्थानाः कालाः संवत्सरगस्रिताः अनुशश्च महसश्च सर्वे समवयन्त्रितं सतैः सर्वैः समाविष्टः ऊरुस्सन्निवर्तते अधिसंवत्सरं विद्यातु तदेव लक्षणे अणुभिश्च महद्भिश्च समारूढप्रदुष्यते संवत्सरप्रत्यक्षेण नाधिसत्त्वप्रदुष्यते पठरो विक्लिदः पिङ्गः एतद्वरुणलक्षणं यत्रैतदुपदृश्यते सहस्रं तत्र नीयते एकगुंशिशिरो नानामुखे कृत्स्नं तद्रुतलक्षणम् उभयतः सप्तेन्द्रियाणि जल्पितन्त्वेव दिह्यते शुक्लकृष्णे संवत्सरस्य दक्षिणवामयोः पार्श्वयोः तस्यैषा भवति सुक्रन्ते अन्यद्युजतन्ते अन्यतो विषुरूपे अहनिध्यौरिवासे विश्वाहिमाया अवशिस्वधावः भद्राते पूषन्निहरातिरस्त्विति नात्र भुवनं न पूषा न पशवः नादित्यः संवत्सर एव प्रत्यक्षेण प्रियतमं विद्यातु
एतद्वै संवत्सरस्य प्रियतमगुं रूपं योऽस्य महानद्दवत्पश्यमानो भवति इदं पुण्यं कुरुष्वेति तमाहरणं दध्यातु साकञ्जानागुं सप्ततमाहुरेकजं षडुध्यमा ऋषयो देवजा इति तेषामिष्टानि विहितानि धामसः स्तात्रे रेजन्ते कृतानि रूपसः को नु मर्या अमिधितः सखा सखायमब्रवीत् जहाको अस्मधीशते यस्तित्याय सखि विदगुं सखायं न तस्य वाच्यपि भागो अस्ति यदीगुं शृणोत्यलकगुं शृणोति न हि प्रवेद सुकृतस्य पन्थामिति ऋतुर्ऋतुनानुध्यमानः विननादाभिधावः षष्ठ्यच्छत्रिगुं सखावल्गाः शुक्लकृष्णौ च साष्टिकौ सारागवस्त्रैर्जलदक्षः वसन्तो वसुभिः सह संवत्सरस्य सवितुः प्रैषकृत्प्रथमस्मृतः अमूनादयतेत्यन्यानो अमोघश्च परिरक्षतः एतावाच प्रयुज्यन्ते यत्रैतदुपदृश्यते एतदेव विजानीयातु प्रमाणं कालपर्यये विशेषणं तु वक्ष्यामः ऋतूनान्तन्निबोधतां शुक्लभासा रुद्रगणः ग्रीष्मेणावर्तते सः निजहन् पृथिवीगुं सर्वां ज्योतिषा प्रतिख्येन सह विश्वरूपाणि वासा गुंसीम् आदित्यानान्निबोधतां संवत्सरेणं कर्मफलं वरुषाभिर्तदतागुं सः अदुःखो दुःखचक्षुरिव तद्मापीत इव दृश्यते शीतेन आव्यधयन्निव रुरुदक्ष इव दृश्यते ह्लादयते ज्वलतश्चैव श्याम्यतश्चास्य चक्षुषे या वै प्रजा बृग्गस्यन्ते संवत्सरात्ता बृग्गस्यन्ते याः प्रतितिष्ठन्ते संवत्सरेताः प्रतितिष्ठन्ते वर्षाभ्य इत्यर्थः अक्षिदुःखोऽत्यतस्यैव विप्रसन्ने कनीनिके आङ्क्ते चाध्घनन्नास्ति रुहूणान्तन्निबोधतां कनकाबाणि वासा गुंसीम् अहतानि निबोधताम् अन्नमसृणीतमृज्मीताम् अहं वो जीवनप्रदः एतावाच प्रयुज्यन्ते शरद्यत्रोपदृश्यते अभिधोन्वन्तो विघ्नन्त इव वातवन्तो मरुद्गणाः अमुतो जेतुमिषुमुखमिव सन्नद्धाः सहददृशेः अपद्वस्तैर्वस्तिवर्णैरिव विशिखासक्कवर्धिनः अक्रुद्धस्य योऽस्यमानस्य क्रुद्धस्येव लोहिनी ये मतश्चक्षुषे विद्यातु अक्ष्णयोः हक्षिपणोरिव दुर्भिक्षं देवलोकेषु मनूनामुदकं गृहे एतावाच प्रवदन्तीः वैद्युतो यान्ति शैशिरीः ता अग्निः पवमाना अन्वैक्षत यः जीविकामपरिपश्यन्नु तस्यैषा भवति इहेह वस्वतपसः मरुतः सूर्यत्वचः शर्मसप्रथा आवृणे अतिताम्राणि वासा गुंसीम् अस्थिवज्नि च तग्नि च विश्वे देवा विप्रहरन्ति अग्निजिह्वा असश्चत नैव देवो न मर्त्यः न राजा वरुणो विभुः नाग्निर्नेन्द्रो न पवमानः मातृक्कच्च न विद्यते दिव्यस्यैका धनुरात्निः पृथिव्यामपराश्रिता तस्येन्द्रो वम्रिरूपेण धनुर्ज्यामशिनः स्वयं तदिन्धधनुरित्यज्यम् अभ्रवर्णेषु चक्षते एतदेव शय्योर्भार्हस्पत्यस्य एतद्रुद्रस्य धनुः रुद्रस्य त्वेव धनुरात्निः शिरवुत्पिपेष सप्रवर्ग्यो भवतु तस्माद्यः सप्रवर्ग्येण यज्ञेन यजते रुद्रस्य शिरप्रददाति नैनगुं रुद्र आरुको भवति य एवं वेद अत्योर्ध्वाक्षोतिरश्चातु शिशिरप्रदृश्यते नैव रूपन्न वासा गुंसी न चक्षुप्रतिदृश्यते अन्योन्यं तु न यज्ञस्रातः ततस्तद्देव लक्षणं लोहितो हिषाशीर्ष्णिः सूर्यस्योदयनं प्रति त्वङ्करोषिण्यञ्जलिकां त्वङ्करोषि निजानुकां निजानुकामेऽन्यञ्जलिकाम् अमीवाचमुपासतामिति तस्मै सर्वऋतवो नमन्ते मर्यादाकरत्वात् प्रपुरोधां ब्राह्मण आप्नोति य एवं वेद सकलु संवत्सर एतैः सेनानीभिः सह
इन्द्राय सर्वान् कामान् विवहति सद्रप्सः तस्यैषा भवति अवद्रप्सो अगुं सुमतिमतिष्ठतु इयानकृष्णो दशभिस्सहस्रैः आवर्तमिन्दः सच्चाधमन्तम् उपस्नुह्यतं नृमणामदध्रामिति एतयैवेन्द्रस्थला वृक्षा सह असुरान् परिवृच्छति पृथिव्यगुं सुमतिं तामन्ववस्थितः संवत्सरो दिवञ्च नैवं विदुषाचार्यान्ते वासिनौ अन्योन्यस्मै द्रुह्यातां यो द्रुह्यति प्रस्यते स्वर्गाल्लोकात् युत्ऋतुमण्डलानि सूर्यमण्डलान्याख्याहिकाः अदवोर्ध्वगुं सनिर्वचनाः आरोहो भ्राजपटरपतङ्गः स्वर्णरो ज्योतिषीमान् विभाषः ते अस्मै सर्वे दिवमातपन्ति ऊर्जन्दुहान अनपस्फुरन्त इति कश्यपोऽष्टमः समहामेरुन्न जहाति तस्यैषा भवति यत्ते शिल्पं कश्यपरोचनावतु इन्द्रियावत्पुष्कलं चित्रभानुं यस्मिन् सूर्या अर्पिता सप्तसाकं तस्मिन् राजानमिति विश्रयेममिति ते अस्मै सर्वे कश्यपा ज्योतिर्लभन्ते तान् सोमः कश्यपा ददि निर्धमति व्रस्ताकर्मकृतिवैवं प्राणो जीवानीन्द्रियजीवानि सप्तशीर्षण्या प्राणाः सूर्या इत्याचार्याः अपश्यमहमेता सप्तसूर्यानिति पञ्चकर्णो वास्यायनः सप्तकर्णश्च प्लाक्षिः आनुश्रिविक एव नौ कश्यप इति उभौ वेदयिते न हि सेकुमिव महामेरुं गन्तुम् अपश्यमहमेधः सूर्यमण्डलं परिवर्तमानं गार्यप्राणत्रातः गच्छन्तमहामेरुम् एकञ्च जहतं भ्राजपर्वपतङ्गानिहणे तिष्ठन्नातपन्ते तस्मादिहतप्त्रितपाः अमुत्रेतरे तस्मादिहातप्त्रितपाः तेषामेषा भवति सप्तसूर्या दिवमनुप्रविष्टाः तानन्वेति पतिविदक्षिणावानं ते अस्मै सर्वे घृतमातपन्ति ऊर्जन्दुहान अनपस्फुरन्त इति सप्तत्रियः सूर्या इत्याचार्याः तेषामेषा भवति सप्तदिशो नानासूर्याः सप्तहोतारुद्विचः देवा आदित्या ये सप्त तेभिः सोमाभिरक्षण इति तदप्याम्नायः दिग्भ्राजऋतून् करोति एतयैवावृता सहस्रसूर्यताय इति वै सम्पायनः तस्यैषा भवति यद्याव इन्द्रते शतगुं शतं भूमिः उत स्युः नत्वा वज्रं सहस्रगुं सूर्याः अनुनजातमष्टरोदसी इति नानालिङ्गत्वादुतूनां नानासूर्यत्वम् अष्टौ तु व्यवसिता इति सूर्यमण्डलान्यष्टातवोर्ध्वं तेषामेषा भवति चित्रं देवानामुदगाधनीकं चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राध्या वा पृथिवी अन्तरिक्षं सूर्य आत्मा जगतस्तस्तुषश्चेति वेदमभ्रन्निविशते वायगुं संवत्सरो मितः क्वाहक्वेयं देवरात्रिं क्व मासा ऋतवस्रिताः अर्धमासा मुहूर्ताः निमेषास्तुष्टिभिः सह क्वेमा आपो निविशन्ते यदीतो यान्ति सम्प्रति काला अप्सु निविशन्ते आपः सूर्ये समाहिताः अभ्राण्यपप्रपद्यन्ते युध्यः सूर्ये समाहिता अनवर्णे इमे भूमिं इयञ्चासौ शरोधसी किग्गस्युतत्रान्तराभूतं येनेमे विदृते उभे विष्णुना विदृते भूमिं इति वत्सस्य वेदनां इरावती देणुमतिः भूतं सूयवसनी मनुषे दशस्ये यष्टब्नाध्रोदसी विष्णवेते दादर्दपृथिवीमवितो मयूखैः किं तद्विष्णोर्बलमाहुः का दीप्तिः किं परायणम् एको यद्दारयद्देवः रेजति रोदसी उभे पाताद्विष्णोर्बलमाहुः अक्षरा आद्दीप्तिरुच्यते त्रिपदाद्दारयद्देवः यद्विष्णोरेकमुत्तमम् अग्नयो वायवश्चैव एतदस्य परायणं पृच्छामि त्वा परं मृत्युम् अवमं मध्यमं चतुं लोकञ्च पुण्यपापानाम् एतत् पृच्छामि सम्प्रति
अमुमाहुः परं मृत्युं पवमानन्तु मध्यमम् अग्निरेवावमो मृत्युः चन्द्रमाश्चतुरुच्यते अनाभोः परं मृत्युं पापा सय्यन्ति सर्वदा आभोगास्त्येव सय्यन्ति यत्र पुण्यकृतो जनाः ततो मध्यममायन्ति चतुमग्निं च सम्प्रति पृच्छामि त्वा पापकृतः यत्र यातयते यमः त्वन्नस्तद्ब्रह्मन् प्रब्रूहि यदि वेत्ता सतो गृहान् कश्यपादिता सूर्याः पापा निघ्नन्ति सर्वदा रोदस्योरन्तर्देशेषु तत्र न्यस्यन्ते वासवैः ते शरीरा प्रपद्यन्ते यदा पुण्यस्य कर्मणः अपान्यपादकेशासः तत्र ते योनिजा जनाः मृत्वा पुनर्मृत्युमापद्यन्ते अध्यमाना स्वकर्मभिः अशातिकाकृमय इव ततः पूयन्ते वासवैः अपैतं मृत्युञ्जयति एवं वेद सकल्वैवं यद्ब्राह्मणः दीर्घश्रुत्तमो भवति कस्य पश्यातिथि सिद्धगमनः तस्यैषा भवति आयस्मिन् सप्तवासवाः रोहन्ति पूर्व्यारुहः ऋषिर्हदीर्घश्रुत्तमः यन्द्रस्य घर्मो अधितिरिति कस्य पप्पस्य को भवति यः सर्वं परिपश्यतीति सौक्ष्म्यातु अदाग्नेरष्टपुरुषस्य तस्यैषा भवति अग्नेनय सुपथा राये अस्मान् विश्वानि देववयुनानि विद्वान् युयोध्यस्मज्जुहुराणमेनः भूयिष्ठान्ते नम उक्तिं विदेमेति अग्निश्च जातवेदाश्च सहोजा अजिरा प्रभुः वैश्वानरो नर्यापाश्च पङ्क्तिराधाश्च सप्तमः विसर्पेवाष्टमोऽग्नीनां एतेष्टौ वसवः क्षिता इति यदद्वेवाग्नेरश्चिर्वर्णविशेषाः नीलाशिश्च पीतकाशिश्चेति अदवायोरेकादशपुरुषस्यैकादशस्त्रीकस्य प्रव्राजमाणा व्यवदाताः याश्च वासुकि वैद्युताः रजता परुषा श्यामाः कपिला अतिलोहिताः ऊर्ध्वा अवपतन्ताश्च वैद्युत इत्येकादश नैनं वैद्युतो हि नस्ति य एवं वेद सहोवाच व्यासपाराचर्यः युद्युद्वदमेवाहं मृत्युमयीच्छमिति न त्वकामगुं हन्ति एवं वेद अदगन्धर्वगणाः स्वानभ्राट् अङ्घारिर्बम्भारिः अस्तस्सु हस्तः कृशानुर्विश्वावसुः मूर्धन्वान् सूर्यवच्चाः कृतरित्येकादश गन्धर्वगणाः देवाश्च महादेवाः रश्मयश्च देवाकरगिरः नैनं करोहि नस्ति एवं वेद गौरी विमाय शरणानि तक्षति एकपदी द्विपदी सा चतुष्पदी अष्टापदी नवपदी बभूविषी सहस्राक्षरा परमे व्योमन्निति वाचो विशेषणम् अधनिगतव्याख्याताः तानुक्रमिष्यामः वराहवस्वतपसः विद्युन्महसो धूपयः स्वापयो गृहमेधाश्चेत्येते ये चेमेशिमि विद्विषः पर्जन्याः सप्तपृथिवीमपि वर्षन्ति वृष्टिभिरिति ये तयैव विभक्तिविपरीताः सप्तभिर्वातैरुधीरिताः अमूल्लोकानपि वर्षन्ति तेषामेषा भवति समानमेतदुदकम् उच्चैत्यवशाहभिः भूमिं पर्जन्या जन्वन्ति दिवं जन्वन्त्यग्नय इति यदक्षरं भूतकृतं विश्वे देव उपासते महर्षिमस्य गोप्तारं जमदग्निमकुर्वतां जमदग्निराप्यायते छन्दोभिश्चतुरुत्तरैः राज्ञः सोमश्च तुप्तासः ब्रह्मणा वीर्यावतां शिवानप्रदिशो दिशः तच्चैयोरावृणीमहे गातु यज्ञाय गातु यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शन्नो अस्त्वद्विपदे चञ्चतुष्पदे सोमपा असोमपा इति निगधव्याख्याताः सहस्रहृदयं भूमिः
परं व्योमसहस्रवृतो अश्विना बुज्यूना सत्यां विश्वस्य जगतस्पतिं जाया भूमिपतिर्व्योमा वितुनन्ता अतुर्यतुः पुत्रो बृहस्पतिरुद्रः सरमा इति स्त्रीपुमं शुक्रं वा मन्यद्यजतं वा मन्यतु विषुरूपे अहनिध्यौरिवस्तः विश्वाहि माया अपदस्वदावन्तौ भद्रावां पोषणा विहरातिरस्तु वासा आत्यौ चित्रौ जगतो निदानौ द्यावा भूमि शरदः सकुंसकायौ तावस्विनारसभा आस्वाहवं मे सुबस्पति आगतगुं सूर्ययासः त्युग्रोह बुज्जुमस्विनोद मेघे रयन्न कश्चिन्ममृवाम् अवाहाः तमोहतुर्नौभिरात्मन्वतीभिः अन्तरिक्षप्रद्भिरबोधकाभिः तिस्रः क्षपस्त्रिरः तीव्रजद्भिः नासत्या उज्जुमुहतु पतङ्गैः समुद्रस्य तन्वन्नार्द्रस्य पारे त्रिवीरतैः शतपद्भिः षडश्वैः सवितारं वितन्वन्तम् अनुबध्नाति चाम्बरः आपपूरुषं वरश्चैव सवितारे पशो भवतु त्यगुं सुतुप्तं विदित्वैव बहुसोमगिरं वशीम् अन्वेदुग्रो वक्रियान्तम् आयसोमान् सोमतृप्सुषु ससङ्ग्रामस्तमोऽद्योत्योतः वाचोघाप्यपाति ततो सतद्गोभिस्तवात्येत्यह्ने रक्षसारन्विताश्च ये अन्वेति प्रवृत्त्यास्तः एवमेतौस्थो अश्विनां ते एतेऽध्युपृथिव्योः अहरहर्गर्भं ददाते तयोरेतौ वत्सावहोरात्रे पृथिव्या अहः दिवो रात्रिः ता अविसृष्टौ दम्पती एव भवतः तयोरेतौ वत्सौ अग्निश्चादित्यश्च रात्रेर्वत्सः श्वेत आदित्यः अन्योऽग्निः ताम्रो अरुणः ता अविसृष्टौ दम्पती एव भवतः तयोरेतौ वत्सौ वुत्रश्च वैद्युतश्च अग्नेर्वृत्रः वैद्युत आदित्यस्य ता अविसृष्टौ दम्पती एव भवतः तयोरेतौ वत्सौ उष्मा च नीहारश्च वृत्रस्योष्मा वैद्युतस्य नीहारः तौ तावेव प्रतिपद्येते सेयगुं रात्रि गर्भिणी पुत्रेण संवसते तस्या वा एतदुल्भणं यद्रात्रौ रश्मयः यदा गोर्गर्भिण्या उल्भणम् एवमेतस्या उल्भणं प्रजयिष्णुप्रजया सपशुभिश्च भवति एवं वेद एतमुद्यन्तमपि यन्तं चेति आदित्यपुण्यस्य वत्सः अथ पवित्राङ्गिरसः पवित्रवन्तः परिवाजमासते पितैषां प्रत्नो अभिरक्षति व्रतं महःसमुद्रं वरुणस्तिरोधते धीरा इच्छे कुरुद्धनुरेश्वारपं पवित्रन्ते विततं ब्रह्मणस्पते प्रभुर्गात्राणि पर्येषि विश्वतः अतप्ततनोर्नतदामो अश्नुते श्रुता स यद्वहन्तस्तः समासत ब्रह्मादेवानाम् असतः सद्येततक्षुः ऋषयः सप्तात्रिश्च यतु सर्वे त्रयो अगस्त्यश्च नक्षत्रैः सङ्कृतो वसन्नो अदसवितस्यावा स्वस्यावर्तिकामस्याम् अमीयवृक्षा निहता स उच्चां नक्तं ददृशे कुहचिद्दिवेयुः नक्तं ददृश्ये कुहचिद्दिवेयुः अतब्दानि वरुणस्य व्रतानि विशिकाशश्चन्द्रमा नक्षत्रमेति तस्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् तस्सवितुर्वृणीमहे वयं देवस्य भोजनं श्रेष्ठगुं सर्वधातमं तुरम्भगस्य धीमहि अपागूहत सवितातृभीनो सर्वान् दिवो अन्धसः नक्तन्तान् यववन्दृशे अस्त्वस्ना सम्भविष्यामः नाम नामैव नाम मे न पुगुंसकुम्पमाग्यस्त्रिस्मि स्थावरोऽस्म्यदजङ्गमः यजे यक्षिहष्टाहे च मया भूतान्ययक्षतां पशवो मम भूतानि अणुबन्धोऽस्म्यहं विभुः श्रयः सतीः ता उमे पुगुंस आहुः पश्य दक्षान्नवान्नविषेतन्दः पश्य दक्षन्वान्नविचेतदन्दः कविर्यपुत्रः स इमाचिकेताम् यस्ताविजानात् सवितुः अन्धो मणिमविन्दतु तमनङ्गुलिरावयतु अग्रेव प्रत्यमुञ्चतु
तमजिह्वा असश्चताम् ऊर्ध्वमूलमवाच्चाकम् वृक्षय्यो वेद सम्प्रतिं न स जातु जनः सद्दध्यातु मृत्युर्मामारयादितिः अहितगुं हृदितं गीतं वीणापनबलाशितं मृतं जीवं च यत्किञ्चितो अङ्गानि स्नेव विद्यततो अतृस्य गतृस्य ध्यायतु अस्माज्जाता मे मिदूचरन्नु पुत्रो निर्वृत्या वै देहः अचेतायश्च चेतनः सतं मणिमविन्धतु सोऽनङ्गुलिरावयतु सोऽग्रीवप्रत्यमुञ्चतु सोऽजिह्वो असश्चतां नैतवृषिं विदित्वा नगरं प्रविशेतु यदि प्रविशेतु हितौ चरित्वा प्रविशेतु तस्सम्भवस्य व्रतम् आतमग्नेरदं तिष्ठाम् एका आश्वमेकयोजनम् एकचक्रमेकधुरं वातध्राजिगतिं विभो नरिष्यति न व्यदते नास्याक्षो याति सज्जति यच्वेतान् रोहितागुश्चाग्नेः रते युक्त्वादितिष्ठति एकया शतशिभिश्च स्वभूते द्वाभ्यामिष्टये विगुंसत्या च तुषिभिश्च वहसे त्रिगुंसता च नियद्भिर्वायविहता विमुञ्चाम् आतनुष्व प्रतनुष्व उद्दमाधमसन्धमाम् आदित्ये चन्द्रवर्णानां गर्भमादेहि यः पुमान् इतः सिक्तगुं सूर्यगतं चन्द्रमसेरसङ्कृधिं वारादं जनयाग्रेऽग्निं य एको रुद्रविच्यते असङ्ख्याता सहस्राणि स्मर्यते न च दृश्यते एवमेतन्निबोधताम् आमन्द्रैरिन्द्रहरिभिः याहि मयूररोमभिः मात्वा केचिन्निये मुरिन्नपासिनः ददन्वेवता इहि मामन्द्रैरिन्द्रहरिभिः यामि मयूररोमभिः मामाके चिन्नये मुरिन्नपासिनः नितन्वेवताम् इमीम् अनुभिश्च महद्भिश्च निगृह्स्वैरसमायुतैः कालैर्हरित्वमापन्नैः इन्द्राया हि सहस्रयुको अग्निर्विभ्राष्टिवसनः वायुस्वेतसिकदृकः संवत्सरो विषुवर्णैः नित्यास्तेऽनुचरास्तव सुब्रह्मण्योगुं सुब्रह्मण्योगुं सुब्रह्मण्यो इन्द्रागश्च हरिव आगच्छ मेधातिथेः मेषवृष्णस्वस्य मेने गौरावस्कन्द्यन्नहल्यायै जारां कौशिकब्राह्मणगौतमब्रुवाणाम् अरुणास्वा इहागताः वसवपृथिवीक्षितः अष्टौ दिग्वाससोऽग्नयः अग्निश्च जातवेदा आश्चेत्येते ताम्रास्वा आस्ताम्ररदाः ताम्रवर्णा आस्तदासिताः दण्डहस्ता आक्कादग्धतः युतो रुद्रा पराङ्गताः उक्तग्रस्तानं प्रमाणं च पुरहिता बृहस्पतिश्च सविता च विश्वरूपैरिहागतां तदेनोदकवर्त्मनाम् अप्सुषायि तद्वयोः उक्तो वेषो वासागुंसि च कालावयवाणामृतप्रतीज्यां वासात्या इत्यस्विनोः कोऽन्तरिक्षे शब्दं करोतीति वासिष्ठौ रोहिणो मीमागुंसां चक्रे तस्यैषा भवति वास्रेव विद्युतिति ब्रह्मण उदरनमसि ब्रह्मण उदीरनमसि ब्रह्मण आस्तरनमसि ब्रह्मण उपस्तरनमसि अष्टयोनीमष्टपुत्राम् अष्टपत्नीमिमां महीम् अहं वेदन मे मृत्युः न च मृत्युरगाहरतु अष्टयोन्यष्टपुत्रम् अष्टपदिदमन्तरिक्षम् अहं वेदन मे मृत्युः न च मृत्युरगाहरतु अष्टयोनीमष्टपुत्राम् अष्टपत्नीममोन्दिवम् अहं वेदन मे मृत्युः न च मृत्युरगाहरतु सुत्रामाणं महीमूषु सुत्रामाणं महीमूषु अदितिद्यौरदितिरन्तरिक्षम् अदितिर्माता स पिता स पुत्रः विश्वे देवा अदितिः पञ्चजनाः अदितिर्जातमदितिर्जनित्वम् अष्टौ पुत्रासो अदितेः ये जातास्तन्वः परीं देवाम् उपप्रैः सप्तभिः परामाट्टाण्डमास्यतु सप्तभिः पुत्रैरदितिः उपप्रैत्पूर्व्यं युगं प्रजायै मृत्यवे ततो परामार्ताण्डमापरदितिं ताननुक्रमिष्यामः मित्रश्च वरुणश्च धाता च आर्यमा च अगुंसश्च भगश्च इन्द्रश्च विवस्वागुश्चेत्येते हिरण्यगर्भो हगुंसः सुशिषतो ब्रह्मजज्ञानं तदित्पदमिति गर्भप्राजापत्यः अधपुरुषः सप्तपुरुषः
योऽसौ तपन्नुदेति स सर्वेषां भूतानां प्राणानादायोधेति मामे प्रजायामा पशूनां मम प्राणानादायोधगाः असौ योऽस्तमेति स सर्वेषां भूतानां प्राणानादायास्तमेति मामे प्रजायामा पशूनां मम प्राणानादायास्तङ्गाः असौ य आपूर्यते स सर्वेषां भूतानां प्राणैरापूर्यते मामे प्रजायामा पशूनां मम प्राणैरापूरिष्टाः असौ योपक्षीयते स सर्वेषां भूतानां प्राणैरपक्षीयते मामे प्रजायामा पशूनां मम प्राणैरपक्षेष्ठाः अमूलनक्षत्राणि सर्वेषां भूतानां प्राणैरपप्रसर्पन्ति सर्पन्ति च मामे प्रजायामा पशूनां मम प्राणैरपप्रसुपतमोऽसृपत इमे मासाश्चार्धमासाश्च सर्वेषां भूतानां प्राणैरपप्रसर्पन्ति सर्पन्ति च मामे प्रजायामा पशूनां मम प्राणैरपप्रसुपतमोऽसृपत ऋतवः सर्वेषां भूतानां प्राणैरपप्रसर्पन्ति सर्पन्ति च मामे प्रजायामा पशूनां मम प्राणैरपप्रसुपतमोऽसृपत अयगुं संवत्सरः सर्वेषां भूतानां प्राणैरपप्रसर्पति सर्पति च मामे प्रजायामा पशूनां मम प्राणैरपप्रसुपतमोऽसृप इदमहः सर्वेषां भूतानां प्राणैरपप्रसर्पति सर्पति च मामे प्रजायामा पशूनां मम प्राणैरपप्रसुपतमोऽसृप इयगुं रात्रिः सर्वेषां भूतानां प्राणैरपप्रसर्पति सर्पति च मामे प्रजायामा पशूनां मम प्राणैरपप्रसुपतमोऽसृप मम प्राणैरपप्रसुमोऽसृप ॐ भूर्भुवस्वः एतद्वो मिथुनं मानो मिथुनगं रेढ्वम् अदादित्यस्याष्टपुरुषस्य वसूनामादित्यानागस्ताने स्वदेशाभाणीं रुद्राणामादित्यानागस्ताने स्वदेशाभाणीं आदित्यानामादित्यानागस्ताने स्वदेशाभाणीं सतागुं सत्यानाम् आदित्यानागस्ताने स्वदेशाभाणीं अभिधोन्वतां विघ्नतां वातवतां मरुताम् आदित्यानागस्ताने स्वदेशाभाणीं ऋभूनामादित्यानागस्ताने स्वदेशाभाणीं विश्वेशान् देवानाम् आदित्यानागस्ताने स्वदेशाभाणीं संवत्सरस्य सवितुः आदित्यस्य स्थाने स्वदेशाभाणीं ॐ भूर्भुवस्वः रश्मयो वो मिथुनं मानो मिथुनगुं रेढ्वम् आरोगस्य स्थाने स्वदेशाभाणीं भ्राजस्य स्थाने स्वदेशाभाणीं पटरस्य स्थाने स्वदेशाभाणीं पतङ्गस्य स्थाने स्वदेशाभाणीं स्वनरस्य स्थाने स्वदेशाभाणीं ज्योतिषीमतस्य स्थाने स्वदेशाभाणीं विभासस्य स्थाने स्वदेशाभाणीं कश्यपस्य स्थाने स्वदेशाभाणीं ॐ भूर्भुवस्वः आपो वो मिथुनं मानो मिथुनगुं रेढ्वम् अदवायोरेकादशपुरुषस्यैकादशस्त्रीकस्यां प्रभ्राजमानानागुं रुद्राणागस्ताने स्वदेशाभाणीं युवदातानागुं रुद्राणागस्ताने स्वदेशाभाणीं वासुकि वैद्युतानागुं रुद्राणागस्ताने स्वदेशाभाणीं रजतानागुं रुद्राणागस्ताने स्वदेशाभाणीं परुषानागुं रुद्राणागस्ताने स्वदेशाभाणीं श्यामानागुं रुद्राणागस्ताने स्वदेशाभाणीं कपिलानागुं रुद्राणागस्ताने स्वदेशाभाणीं अतिलोहितानागुं रुद्राणागस्ताने स्वदेशाभाणीं ऊर्ध्वानागुं रुद्राणागस्ताने स्वदेशाभाणीं औपदन्तानागुं रुद्राणागस्ताने स्वदेशाभाणीं वैद्युतानागुं रुद्राणागस्ताने स्वदेशाभाणीं प्रभ्राजमानीनागुं रुद्राणीनागस्ताने स्वदेशाभाणीं युवदातीनागुं रुद्राणीनागस्ताने स्वदेशाभाणीं वासुकि वैद्युतीनागुं रुद्राणीनागस्ताने स्वदेशाभाणीं रजतानागुं रुद्राणीनागस्ताने स्वदेशाभाणीं परुषानागुं रुद्राणीनागस्ताने स्वदेशाभाणीं श्यामानागुं रुद्राणीनागस्ताने स्वदेशाभाणीं कपिलानागुं रुद्राणीनागस्ताने स्वदेशाभाणीं अतिलोहितीनागुं रुद्राणीनागस्ताने स्वदेशाभाणीं ऊर्ध्वानागुं रुद्राणीनागस्ताने स्वदेशाभाणीं औपतन्तीनागुं रुद्राणीनागस्ताने स्वदेशाभाणीं वैद्युतीनागुं रुद्राणीनागस्ताने स्वदेशाभाणीं ॐ भूर्भुवस्वः रूपाणि वो मिथुनं मानो मिथुनगुं रेढ्वम्
अदाग्नेरष्टपुरुषस्य अग्ने पूर्वदिश्यस्य स्थाने स्वदेशाभाणीं जातवेदसुपदस्य स्थाने स्वदेशाभाणीं सहोजशो दक्षिणदिश्यस्य स्थाने स्वदेशाभाणीं अजिरा प्रभवदिश्यस्य स्थाने स्वदेशाभाणीं वैश्वानरस्यापरदिश्यस्य स्थाने स्वदेशाभाणीं नर्यापसपदिश्यस्य स्थाने स्वदेशाभाणीं पङ्क्तिराधसपदग्दिश्यस्य स्थाने स्वदेशाभाणीं विसर्पिन उपदिश्यस्य स्थाने स्वदेशाभाणीं ॐ भूर्भुवस्वः दिशो वो मिथुनं मानो मिथुनगुं रेढ्वं दक्षिणपूर्वस्यां दिशि विसर्पे नरकः तस्मान्नः परिपाहि दक्षिणापरस्यां दिशि विसर्पे नरकः तस्मान्नः परिपाहि उत्तरापूर्वस्यां दिशि विषादी नरकः तस्मान्नः परिपाहि उत्तरापरस्यां दिशि विषादी नरकः तस्मान्नः परिपाहि आयस्मिन् सप्तवासवा इन्द्रियाणि च तक्रतवित्येते इन्द्रघोषावो वसुपुरस्तादुपदधतां मनोजवसोऽप्युत्तरदक्षुपदधतां प्रचेतावो रुद्रैः पश्चादुपदधतां विश्वकर्माव आदित्यैरुत्तरतुपदधतां त्वष्टावो रूपैरुपरिष्टादुपदधतां संज्ञानं वः पश्चादितिम् आदित्यः सर्वोऽग्निपृथिव्यां वायुरन्तरिक्षे सूर्यो दिवीं चन्द्रमा दिक्षु नक्षत्राणि स्वलोके एवा ह्यग्ने एवा हि वायो एवा हि इन्द्रां एवा हि पूषन् एवा हि देवाः आपमापामपः सर्वाः अस्मादस्मादितो मुतः अग्निर्वायुश्च सूर्यश्च सह सञ्चस्करद्धियां वायुवस्वारश्मिपतयः मरीच्यात्मानो अद्रुहः देवेर्भुवनसुवरीः पुत्रवत्वायमेषुतां महानाम्नीर्महामाणाः महसो महसस्वः देवे पर्जन्यसुवरीः पुत्रवत्वायमेषुताम् अपासृष्टिमपारक्षः अपासृष्टिमपारघम् अपा आघ्रामपचावर्त्यम् अपदेवीरितोहितां वज्रं देवीरजितागुश्च भुवनं देवसूवरीः आदित्यानदितिं देवीं योनिनोद्वमुदीशतां भद्रं कर्णे विशृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः विषेम देवहितैयदायुः स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्ददातु केतवो अरुणासश्च ऋषयो वातरशनाः प्रतिष्ठागुंसतधाहि समाहितासो सहस्रधायसं शिवानस्यन्तमा भवन्तु दिव्या आपवोषदयः सुमृडीका सरस्वती माते व्योमसन्दृशे योपां पुष्पं वेदां पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमा वा अपां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति य एवं वेदां योपामायतनं वेदाम् आयतनवान् भवति अग्निर्वा अपामायतनम् आयतनवान् भवति यो अग्नेरायतनं वेदाम् आयतनवान् भवति आपो वा अग्नेरायतनम् आयतनवान् भवति एवं वेदां योपामायतनं वेदाम् आयतनवान् भवति वायुर्वा अपामायतनम् आयतनवान् भवति यो वायोरायतनं वेदाम् आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति एवं वेदां योपामायतनं वेदाम् आयतनवान् भवति असौ वै तपन्नपामायतनम् आयतनवान् भवति यो मुष्यतपत आयतनं वेदाम् आयतनवान् भवति आपो वा अमुष्यतपत आयतनम् आयतनवान् भवति एवं वेदां योपामायतनं वेदाम् आयतनवान् भवति चन्द्रमा वा अपामायतनम् आयतनवान् भवति यश्चन्द्रमस आयतनं वेदाम् आयतनवान् भवति आपो वै चन्द्रमस आयतनम् आयतनवान् भवति एवं वेदां योपामायतनं वेदाम् आयतनवान् भवति नक्षत्राणि वा अपामायतनम् आयतनवान् भवति यो नक्षत्राणाम् आयतनं वेदाम्
आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति पर्जन्यो वा अपामायतनम् आयतनवान् भवति यः पर्जन्यस्यायतनं वेद आयतनवान् भवति आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति संवत्सरो वा अपामायतनम् आयतनवान् भवति यः संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति य एवं वेद यो अप्सुनाभं प्रतिष्ठितां वेद प्रत्येव तिष्ठति इमे वै लोका अप्सु प्रतिष्ठिताः तदेशाभ्यनोक्ताम् अपागुं रसमुदयगुं सन्नं सूर्ये शुक्रगुं समाभृतम् अपागुं रसस्य यो रसः त्वं वो गृह्णामित्युममिति इमे वै लोका अपागुं रसः ते मुस्मिन्नादित्ये समाभृताः यानदग्निमुत्तरवेदीं खात्वा अपां पूरयित्वा गुल्पदग्नं पुष्करपर्णैः पुष्करदण्डैः पुष्करैश्च सग्गस्तीर्यां तस्मिन् विहायसे अग्निं प्रणीयोपसमाधाय ब्रह्मवादिनो वदन्ति कस्मात् प्रणीतेयमग्निश्चीयते सा प्रणीतेयमप्सु ह्ययञ्चीयते असौ भुवनेऽप्यनाहिताग्निरेताः तमभित एता अभीष्टका उपदधाति अग्निहोत्रे दर्शपूर्णमासयोः पशुवन्दे चातुर्मास्येषु अदो आहुः सर्वेषु यज्ञक्रतुष्विति एतद्दस्वा आहुस्यण्डिलाः कमग्निं चिनुते सत्रियमग्निं चिन्वाणः संवत्सरं प्रत्यक्षेण कमग्निं चिनुते सावित्रमग्निं चिन्वाणः अमुमादित्यं प्रत्यक्षेण कमग्निं चिनुते नासिकेतमग्निं चिन्वाणः प्राणान् प्रत्यक्षेण कमग्निं चिनुते चातुर्होत्रियमग्निं चिन्वाणः ब्रह्म प्रत्यक्षेण कमग्निं चिनुते वैश्वसुजमग्निं चिन्वाणः शरीरं प्रत्यक्षेण कमग्निं चिनुते उपानुवाक्यमासुमग्निं चिन्वाणः इमान् लोकान् प्रत्यक्षेण कमग्निं चिनुते इममारुणकेतुकमग्निं चिन्वाण इति एवासौ इतश्चावतश्चाविति पाति तमिति यो अग्नेर्मिथूया वेद मिथुनवान् भवति आपो वा अग्नेर्मिथूयाः मिथुनवान् भवति एवं वेद आपो वा इदमासं सलिलमेव स प्रजापतिरेकपुष्करपर्णे समभवतु तस्यान्तर्मनसि कामः समवर्ततां यदगुं सृजेयमिति तस्माद्यत्पुरुषो मनसाभिगच्छति तद्वाचा वदति तत्कर्मणा करोति तदेशाभ्यनोक्तां कामस्तदग्रे समवर्तताधि मनसो रेतप्रथमै यदासीतु सतो बन्धुमसतिरविन्दन् प्रतिप्रतीष्या कवयो मनीषेति उपैनं तदुपनमति यत्कामो भवति एवं वेद सतपो तप्यतां सतपस्तप्त्वा शरीरमधूनुतां तस्यन्मागुं समासेतु ततोरुणाकेतवो वातरशनां ऋषविदतिष्ठन्नो ये नखाः ते वैखानसाः ये वालाः ते वालकिल्याः यो रसः सोपाम् अन्तरतः कूर्मं भूतगुं सत्पन्तं तमब्रवीतुं मम वैत्नुग्मागुंसां समभूतु नेत्यब्रवीतु पूर्वमेवाहमिहासमिति तत्पुरुषस्य पुरुषत्वं सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् भूत्वोदतिष्ठतु तमब्रवीतु त्वं वै पूर्वगुं समभूः त्वमिदं पूर्वः कुरुष्वेति स यत आदायापः अञ्जलिना पुरस्तादुपाददातु एवाह्येवेति तत आदित्यवदतिष्ठतु सा प्राचीदिकूम् अधारुणकेतुर्दक्षिणतोपादधातु एवाह्यग्न इति ततो वा अग्निरुदतिष्ठतु सा दक्षिणाधिकूम् अधारुणकेतुः पश्चादुपादधातु एवाहि वायो इति ततो वायुरुदतिष्ठतु सा प्रतीशीधिकूम् अधारुणकेतुरुत्तरदधातु केतुरुत्तरत उपादधातु अदारुणकेतुरुत्तरत उपादधातु एवाहीन्द्रेति
ततो वा इन्द्रवदतिष्ठतु सोदीचीधिको अदारुणकेतुर्मध्य उपादधातु एवा हि पूषन्निति ततो वै पूषोदतिष्ठतु सेयन्दिको अदारुणकेतुरुपरिष्टादुपादधातु एवा हि देवा इति ततो देवमनुष्या पितरः गन्धर्वाप्सरश्चोतिष्ठन्नु सोर्ध्वाधिको या विप्रुषो विपरापतन्नु अभ्योऽसुरं ताभ्योऽसुरा रक्षागुंसि पिशाचाश्चोदतिष्ठन्नु तस्मात्ते पराभवन् विप्रभ्यो हि ते समभवन् तदेशाभ्यनुक्ताम् आपो हयद्बृहतिर्गर्भवायन् दक्षं दधाना जनयन्ते स्वयंभुं तत इमेऽद्यसृज्यन्त सर्गाः अद्भ्यो वा इदगुं समभूः तस्मादिदगुं सर्वं ब्रह्म स्वयंभितिं तस्मादिदगुं सर्वगुं स्थितिलमिवा द्रवमिवा भवतु प्रजापतिर्वा वततु आत्मनात्मानं विदाय तदेवानुप्राविशतु तदेशाभ्यनुक्ताम् विदाय लोकान् विदाय भूतानि विदाय सर्वा आपदिशोदितश्च विदाय सर्वा प्रदिशोदिशश्च प्रजापतिप्रथमजारुतस्य आत्मनात्मानमपि संविवेशेति सर्वमेवेदमाप्त्वा सर्वमवरुध्य तदेवानुप्रविशति य एवं वेद चतुष्टय्य आपो गृह्णाति चत्वारि वा अपागुं रूपाणि मेघो विद्युतो तनयुत्नुर्वृष्टिः तान् वेवावरुन्धे आतपरितिवर्ष्या गृह्णाति ता पुरस्तादुपदधाति एता वै ब्रह्मवक्षस्य आपः मुकत एव ब्रह्मवक्षसमवरुन्धे तस्मान्मुकतो ब्रह्मवक्षसितरः कूप्या गृह्णाति ता दक्षिणतोपादधाति ता दक्षिणतोपदधाति एता वै तेजस्विनीरापः तेज एवास्य दक्षिणतो ददाति तस्माद्दक्षिणोऽर्धस्तेजस्वितरः स्थावरा गृह्णाति ता पश्चादुपदधाति प्रतिष्ठिता वै स्थावराः पश्चादेव प्रतिष्ठति वहन्तिर्गृह्णाति ता उत्तरमुपादधाति ता उत्तरत उपदधाति ओजसा वा एता वहन्तिरिवोद्गतिरिव आकूजतिरिव धावन्तीः ओज एवास्योत्तरतो ददाति तस्मादुत्तरोद्धवोजस्वितरः संभार्या गृह्णाति ता मध्य उपदधाति इयं वै संभार्याः अस्यामेव प्रतिष्ठति पल्वल्या गृह्णाति ता उपरिष्टादुपादधाति असौ वै पल्वल्याः अमुष्यामेव प्रतिष्ठति दिक्षुपदधाति दिक्षु वा आपः अन्नं वा आपः अद्यो वा अन्नं जायते यदेवाद्योऽन्नं जायते तदवरुन्धे तं वा एतमरुणा केतवो वातरशनां ऋषयो चिन्वन्नं तस्मादारुणकेतुकः तदेशाभ्यनुक्तां केतवो अरुणासश्च ऋषयो वातरशनाः प्रतिष्ठागुं शतधाहि समाहितासो सहस्रदाय समिति शतशश्चैव सहस्रश्च प्रतिष्ठति य एतमग्निं चिनुते य उचैनमेवं वेद जालदग्नि उत्तरवेदीं कात्वाम् अपां पूरयति अपागुं सर्वत्वाह्यां पुष्करपर्णगुं रुक्मं पुरुषमित्युपदधाति तपो वै पुष्करपर्णं सत्यगुं रुक्मः अमृतं पुरुषः एतावद्भावास्ति यावदेततो यावदेवास्ति तदवरुन्धे कूर्वदधाति कूर्ममुपदधाति अपामेवमेधवरुन्धे अदो स्वर्गस्य लोकस्य समष्ट्यै आपमापापः सर्वाः अस्मादस्मादितो मुतः अग्निर्वायुश्च सूर्यश्च सह सञ्चस्करद्दिया इति वायुवस्वारश्मिपतयः लोकं पृणच्छद्रं पृणां यास्त्यस्स परमजाः इन्द्रघोषावो वसुभिरेवाह्येवेति पञ्चशतोपदाति पञ्चशतयोपदधाति पाङ्क्तोऽग्निः यावानेवाग्निः तञ्चुनुते लोकं प्रणया द्वितीयपदधाति पञ्चपदा वै विराट् तस्या वा इयं पादः अन्तरिक्षं पादः द्यौः पादः दिशः पादः
परो रजापादः विराज्येव प्रतितिष्ठति यजेतमग्निं चिनुते यवुचैनमेवं वेद अग्निं प्रणयोपसमाधाय तमवितयेत अभीष्टक उपददाति अग्निहोत्रे दर्शपूर्णमासयोः पशुवन्दे चातुर्मासेषु अदो आहुः सर्वेषु यज्ञक्रतुस्विति अधः स्माहारुणस्वायम्भुवः सावित्र सर्वोऽग्नित्यं सङ्गं मन्यामहे नानावा एते येषामीर्याणि कमग्निं चिनुते सत्रियमग्निं चिन्वाणः कमग्निं चिनुते सावित्रमग्निं चिन्वाणः कमग्निं चिनुते नासिकेतमग्निं चिन्वाणः कमग्निं चिनुते चातुर्होत्रियमग्निं चिन्वाणः कमग्निं चिनुते वैश्वसुजमग्निं चिन्वाणः कमग्निं चिनुते उपानुवाक्यमासुमग्निं चिन्वाणः कमग्निं चिनुते इममारणकेतुकमग्निं चिन्वाण इति वृषावा अग्निः वृषाणो चग्स्पालयेत् हन्येत आस्य यज्ञः तस्मान्नानुसज्जः सोत्तरवेदिषु कृतसन्वीतां सोत्तरवेदिषु कृतचिन्वीताम् उत्तरवेद्यायज्ञश्चेयते प्रजाकामश्चिन्वीतां प्राजापत्यो वा एषो अग्निः प्राजापत्या प्रजावान् भवति एवं वेदां पशुकामश्चिन्वीतां संज्ञानं वा एतत्पशूनां यदापः पशूनामेव संज्ञाने अग्निं चिनुते पशुमान् भवति एवं वेदां वृष्टिकामश्चिन्वीताम् आपो वै वृष्टिः पर्जन्यो वर्षको भवति एवं वेदाम् आमयावी चिन्वीताम् आपो वै भेषजमेवास्मै करोति सर्वमाहुरेति अभिचरग्गश्चिन्वीतां वज्रो वा आपः वज्रमेव भ्रातृव्येभ्यः प्रहरति स्तृणुत एनं तेजस्कामो इशस्कामः ब्रह्मवक्षसकामसुखकामश्चिन्वीताम् एतावद्भावा अस्ति यावदेततो यावदेवास्ति तदवरुन्धे तस्यैतद्व्रतं वरुषतिरदाभेतु अमृतं वा अपः अमृतस्यानन्तरित्यै नाप्सुमोत्तपुरीशं कुर्यात् न निष्ठीवेत् न विवसनस्नायात् गुह्यो वा एषो अग्निः एतस्याग्निरनददाहायां न पुष्करपर्णानि हिरण्यवादितिष्ठेतु न पुष्करपर्णानि हिरण्यं वादितिष्ठेतु एतस्याग्निरनभ्यारोहायां न कूर्मस्यास्नीयात् नोदकस्याघातुकान्येन मोदकानि भवन्ति अघातुका आपः एतमग्निं चिनुते यौचैनमेवं वेधाम् युमानुकं भुवनाशीषधेमां इन्द्रश्च विश्वेश देवाः यज्ञञ्च स्तन्वञ्च प्रजाञ्च आदित्यैरिन्दः सह शेषधातु आदित्यैरिन्दः सगनो मरुद्भिः अस्माकं भूत्वविता तनूनाम् आप्लवस्व प्रप्लवस्व आण्डीभवज मामुः सुकादीन्दुःखनिधनां प्रतिमुञ्चस्व स्वां पुरम् मरीषयस्वायम्भुवाः ये शरीराण्यकल्पयन्नो ते देहं कल्पयन्तु महतेख्यास्मतीर्षतु उत्तिष्ठमास्वप्ताम् अग्निमिच्छध्वं भारताः राज्ञः सोमस्तुतासः राज्ञः सोमस्य तुप्तासः सूर्येण सैषोषसः युगासुवासाः अष्टातिक्राणवद्वारां देवानां पौरयोध्यां तस्यागं हिरण्मयकोशः स्वर्गो लोको ज्योतिषावृतः यो वैतां ब्रह्मणो वेदाम् अमृतेनावृतां पुरीं तस्मै ब्रह्म च ब्रह्मा च आयुक्कीर्तिं प्रजां ददुः विभ्राजमानागुं हरिणीं यशसा सम्परिवृतां पुरगं हिरण्मयीं ब्रह्मां विवेशापराहितां पराङ्गेत्यज्यामयीं पराङ्गेत्यनाशकीं इह चामुत्तचान्वेतीं विद्वान् देवासुरानुभयानुं यत्कुमारी मन्त्रयते यद्योषिद्यत्प्रतिव्रताम् अरिष्ठैयत्किञ्च क्रियते अग्निस्तदनुवेधति असुतासस्तुतासश्च यज्वानो येऽप्ययज्वनः स्वर्यन्तो नापेक्षन्ते इन्द्रमग्निं च ये विदुः सिकतायव संयन्ति रश्मिः समुदीरिताः अस्माल्लोकादमुष्माच्च ऋषिभिरधात् पृश्निभिः अपेतविदं विसर्पतातः एतस्तपुराणाय च नूतनाः अहो बिरद्विरक्तुभिर्व्यक्तम् अहो बिरद्विरक्तुभिर्व्यक्तं यमो ददात् वसानमस्मै नृपणन्तनृपात्वर्यः अकृष्टाये च कृष्टजाः
कुमारीषु कनीनीषु झारिणीषु ये हृताः रेतपीताण्डपीताः अङ्गारेषु ये हुताः उभयान् पुत्रपौत्रकान् युवेहं यमराजगान् शतमिन्नु शरदः अदो यद्ब्रह्म विलभं पितॄणां च यमस्य च वरुणस्याश्विनोरग्नेः मरुतां च विहायसां कामप्रयवनं मे अस्तु सह्येवास्मि सनातनः इति नागो ब्रह्मिश्रवो रायोधनं पुत्राणापो देवीरिहायिताम् विशेष्णीं रुद्रशीर्ष्णीं च अपेतो निरृतगुं हतः प्रतिबादग्गस्वेतकुक्षं निजगघुं शबलोधरं सतान्वाच्याहयासः अग्ने नाशय सन्दृशः ईर्ष्यासूये बुभुक्षां मन्युं कृत्याञ्च धीधिरे रदेन किगुं सुखावताम् अग्ने नाशय सन्दृशः पर्जन्याय प्रगायतां दिवस्पृत्राय मीडुषे स नो यवसमिच्छतु इदं वश पर्जन्याय स्वराजे हृदो अस्त्वन्तरं तद्युयोतां मयो भूर्वातो विश्वकृष्टयः सन्त्वस्मे सुविप्लावोषधिदेवगोपाः योगर्दमोषधीनां गवां कृणोत्यर्भतां पर्जन्यपुरुषीणां पुनर्मामेत्विन्द्रियं पुनरायुः पुनर्भगः पुनर्ब्राह्मणमैथुमां पुनर्द्रविणमैथुमां यन्मेद्य रेतपृथिवीमस्कानं यदोषधीरप्यसद्यदापः इदं तत्पुनराददे दीर्घायुत्वाय वक्षसे यन्मे रेतप्रसिच्यते यन्म आजायते पुनः तेन मामृतं कुरु तेन सुप्रजसं कुरु अद्यस्तिरोदा जायतां तव वैश्रवणः सदा तिरोदेहि सपत्नान्नः ये अपोष्णन्ति केचन त्वाष्ट्रे मायां वै श्रवणः रदगुं सहस्रवन्धुरं पुरश्चक्रगुं सहस्राश्वम् आस्तायाहि नो बलिं यस्मै भूतानि बलिमावहन्ति धनं गावो हस्तिहिरण्यमस्वानम् असामसुमतौ यज्ञियस्यां श्रियं बिभ्रतोन्नमुखीं विराजम् सुदर्शने चक्रौञ्चे च मैनागे च महागिरौ सद्वाट्टारकमन्तां सगुह्नार्यन्नगरन्तवाम् इति मन्त्राः कल्पोतवोर्ध्वं यदि बलिगुं हरेतु हिरण्यनाभये विततये कौबेरायायं बलिः सर्वभूताधिपतये नम इति अथ बलिगुं हृत्वोपतिष्ठेत क्षत्रं क्षत्रं वै श्रवणः ब्राह्मणा वयग्स्मः नमस्ते अस्तु मामाहिगुंसीत् अस्मा प्रविश्यानमध्येते अतमग्निमिन्मादधीतां यस्मिन्ने तत्कर्म प्रयुञ्जीतां तिरोदा भूः तिरोदा भुवः तिरोदा स्वः तिरोदा भूर्भुवस्वः सर्वेषां लोकानामाधिपत्ये सीदेति अततमग्निमिन्दीतां यस्मिन्ने तत्कर्म प्रयुञ्जीतां तिरोदा भूस्वाहां तिरोदा भुवस्वाहां तिरोदा स्वस्वाहां तिरोदा भूर्भुवस्वस्वाहां यस्मिन्नस्य काले सर्वा आहुतिर्हूता भवेयुः अभिब्राह्मणमुखीनाः तस्मिन्नह्नः काले प्रयुञ्जीतां परस्वप्तजनाद्वेपि मा स्वप्रमाध्यन्तमाध्यापयेतु सर्वार्धा सिद्ध्यन्ते एवं वेद क्षुद्यन्यतमजानतां सर्वार्धा न सिद्ध्यन्ते यस्ते विघातको भ्राता ममान्तर्हृदये स्थितः तस्मायमग्रपिण्डं जुहोमि समे एर्धार्मविवधीतुं मयि स्वाहा राजाधिराजाय प्रसखसाहिने नमो वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः केतवो अरुणासश्च ऋषयो वातरचनाः प्रतिष्ठागुं शतधाहि समाहितासो सहस्रदायसं शिवानस्यन्तमा भवन्तु दिव्या आपवोषधयः सुमृडीका सरस्वती माते व्योमसन्दृशे संवत्सरमेतत् चरेतु द्वौ वा मासौ नियमः समासेन तस्मिन् नियमविशेषाः त्रिसवणमुतकोपस्पर्शे चतुर्दकालपालपक्षः स्यात् अहरहर्वापैक्षमस्नीयात् औदुम्बरेभिः समिद्विरग्निं परिचरेतु औदुम्बरेभिः समिद्विरग्निं परिचरेतु पुनर्मामैत्विन्द्रियमित्येतेनानुवाकेन उद्धृतपरिपूता विरुद्धिक्कार्यं कुर्वीताम् असञ्चयान् अग्नये वायवे सूर्याय ब्रह्मणे प्रजापतये चन्द्रमसे नक्षत्रेभ्यः ऋतुभ्यः संवत्सराय वरुणायारुणायेति व्रतहोमाः
प्रवर्ग्यवलादेशः अरुणाक्काण्डर्षयः अरण्ये धीरन्नं भद्रं करिणेवृदित्वे च पित्वा महानामृदकं सग्गस्पर्श महानामिनिर्वृदकं सग्गस्पर्श तमाचार्यो दध्यातं शिवानस्यन्तमेत्योषधीरा लभते सुमृडीकेति भूमिम् एवमपवर्गे धेनुर्दक्षिणां खगुं संवासक्षौमम् अन्यद्वा शुक्लं यथा शक्तिवां एवग्स्वाध्यायधर्मेणाम् अरण्येधीतां तपस्वी पुण्यो भवति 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 ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः तिरैरङ्गैस्तुष्टुवागुं सस्तनूभिः वसेम देवहितैयदायुः स्वस्ति न इन्द्रो वृद्धस्य वाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्तिः शान्तिः शान्तिः।